ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेद्रराजादुदिदोहिनाभि त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यैकृतयत्नकर्म अपिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुधमर्त्यमाना स्वयं जनिष्येऽहमिति ब्रुवाणस्तिरो ददा बर्हिषि विश्वमूर्ते नाभिप्रियाया मदमेरुदेव्याम् त्वमंशधो भूर्षभाभिधाना आलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोद त्वयि त्रिलोकीभृदिराज्यभारं निधाय सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवि गद किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृदादमर्षाद् ववर्ष नास्मिन्न यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन द्व्यदता ं कमनीं जयन्ती मतोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोग्रजन्मां न वा भवन् न वान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तवशेषपुत्रापो बलात् भूसुरभूयमीयु उक्त्वा सुतेभ्योत मुनीन्द्रमध्ये विरक्तिभक्त्यन्विधमुक्तिमार्गं स्वयं वृत्तिम् अधा परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमान, विकारहीनो विपचारकृत्स्ना, मही महीनात्मरसाभिलीन, शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्ग कुडका जले त्वं पापान् ममा पा कुरुवात ना सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द